ॐ श्रीगुरुज्यो नमः हरिः ॐ गणपतिं हवामहे कविं कविनामुपमश्रवस्तमम् ज्येष्ठ राजन् ब्राह्मणाम् ब्राह्मणस्पत्पानः शृण्वन्नोतिभि सीरम् ॐ भद्रं कर्णेभिषूयान् देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टु वा किंसस्तनूभिद्यशेन् देवै तन्यदायोः ना वृद्धश्रवा स्वस्ति पूषा विश्ववेदा स्वस्ति नष्टार्चो अरिष्टनीमिह स्वस्ति नो बृहस्पतिर्दधातु ओम् शान्तिः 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 त्वमेव केवलं कर्तायसि त्वमेव केवलं कर्तायसि त्वमेव केवलं हर्तायसि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वम् साक्षादात्मसि नित्यम् तव पुरस्तात् तव दक्षिणा तव पशश्चात्ता तव वोत्तरा तव चोर्ध्वत्ता तव धरात्तात् सर्वतो माम् पाहि पाहि समन्तात् त्वमानन्दमयस्त्वं ब्रह्ममयः त्वम् सच्चिदानन्दय द्वितीयोऽयसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोध्यसि त्वं ज्ञानमयो विज्ञानमयोध्यसि त्वं ज्ञानमयो विज्ञानमयोथ्यसि वक्रतुण्डमहकायकोटिसूर्यसमप्रभा निर्वीघ्रङ् कुरु मे देव सर्वा कार्येषु नमः ॐ गणपतये नमः गणपतये नमः गं गणपतये नमः शुक्लाम्बरदरं विष्णुं शशिवर्णं चतुर्भुजन् प्रसन्नवदनं ध्यायेत्सर्वा विघ्नोपशान्तये गजाननम् भूतागणादिसेवितन् कपितजम्बूफलसारभक्षितम् पुमासुतन् शोकाविनाशकारणम् नमामि माविघ्नेशापादपङ्कजन् मूषिकवाहनमोदकहस्ता चामर कर्ण विलम्बितसूत्रा वामनरूप महेश्वर पुत्रा विघ्नो विनायक पाद नमस्ते गणानान् त्वम् गणपति गन्धवामहे कविम् कवीनामुपमश्रवस्तमन् ज्येष्ठाराजम् ब्रह्मणाम् ब्रह्मणस्पदान्येकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नोदन्ति प्रचोदयात् अगजानन पद्मार्गम् गजानन महार्निशन् अनेकदन्तम् भक्तानाम् एकदन्तनुपास्महे गजानन पद्मार्कं गजानन महार्निशम् अनेक